क्षीरोदन्वत्प्रदेशे शुचिमनिविलसत्सैकते मौक्तिकानां मालाक्लुप्तस्तनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिवृजितैर्मुक्तपीयूषवशैः आनन्दीनः पुनीयादरुणनिलगदाशङ्कपाणिर्मुकुन्दः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। जय श्रीराम। भूपादौ यस्य नाभिर्वेद असुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोध्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यतीतं त्रिभुवनवपुषं विष्णुमीशं नमामि। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। जय श्रीराम।